अथ घोरकवचं लिख्यते। श्री अघोरभैरवाय नमः। भैरवी उवाच भगवन् करुणाम्भोधे शस्त्रम्भो निधिपारग पुरास्माकं वरो दत्तः तन्दातुं मे क्षमो भव। भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती। यत्किञ्चिन्मनसिष्टं स्यात् तददातुं ते क्षमोऽस्म्यहम्। देवी उवाच अघोरस्य महादेव कवचं देवदुर्लभम्। शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच अघोरकवचं वक्ष्ये महामन्त्रमयं परम्। रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने। अस्य श्री अघोरकवचस्य महाकालभैरव ऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता। कृक्ष्मीं बीजं कश्मां शक्तिकश्मकीलकम्। श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः। अथ मन्त्र अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ अघोरो मे शिव पातु श्री मे घोरो ललाटकम्। ह्रीं घोरो मे अवतान्नेत्रे क्लीं घोरो मे अवताच्छिति। सौत्तरेभ्योऽवताङ्गदक्षिणा सम्पातु सर्वतः क्षं। खं पातु मे शर्वो घोर सर्वोऽवताङ्गलम्। घोरश्च मेऽवतात् स्कन्धौ हस्तौ ज्वलन्नमोऽवतु। ज्वलनः पातु मे वक्षः कुक्षिं प्रज्वलरुद्रकः। पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे अघोररूपभृत्। शिश्नं मे शूलपाणिश्च गुह्यं रुद्र सदावतु। कटिं मे अमृतमूर्तिश्च मेह्रेव्यान्नीलकण्ठकः। उरुचन्द्रजटपातु पातु मे त्रिपुरान्तकः। उरुचन्द्रजटपातु पातु मे त्रिपुरान्तकः। जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान्। अघोरोऽङ्घ्री च मे पातु पादौ मघोरभैरव। पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽवतु। शिरसः पादपर्यन्तं पायान्मे घोरभैरवः। प्रप्राते भैरव पातु मध्याहे वटुकोऽवतु। सन्ध्यायां च महाकालो निशायां कालभैरवः। अर्धरात्रे स्वयं घोरो निशान्ते अमृतरूपधृत्। पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे। पश्चिमे सामवेदो द्यादुत्तरे अथर्ववेदकः। आग्नेयामग्निर्द्यान्मा नैऋत्यान्नित्यचेतन। वायां रौद्ररूपो व्यादैशान्यां कालशासनः। ऊर्ध्वो व्यादूर्ध्वरेताश्च पाताले परमेश्वरः। दश दिक्षु सदा पायादेव कालाग्निरुद्रकः।
अग्निर्मां पातु कालाग्निर्वायोर्मां वायुभक्षक जलादौर्वामुख पातु पथि मां शङ्करोऽवतु निषण्णं योगध्येयो व्याद्गच्छन्तं वायुरूपभृत् गृहे सर्वसदा पातु बहिः पायादृशध्वज सर्वत्र सर्वदा पातु मां घोरोऽथ घोरक रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि द्यूते मारिभये राष्ट्रे प्रलये वादिनाकुले अघोरेभ्योऽथ घोरेभ्यो तान्मां घोरभैरः घोरघोरतरेभ्यो मां पायान् मन्मथ संगरे सर्वतः सर्वसर्वेभ्यो भोजनावसरे हतु नमस्ते रुद्ररूपेभ्योऽवतु मां घोरभैरः सर्वत्र सर्वदा कालं सर्वाङ्गं सर्वभीतिषुहं यं रं लं वं शं शं सं हं लं श अघोरक अघोरास्त्राय फट् पातु अघोरो मां सभैरवः विस्मरितं च यत्स्थानं स्थलं यनरोमवर्जितं तत्सर्वं मामघोरो यान्मामथाघोरसभैरवः भार्यान् पुत्रान् सुहृद्वर्गान् कनया यद्वस्तु मामकं तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरक स्नाने स्तवे जपे पाठे होमे यक्षरमघोरक अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वसर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः श्मीं मीं तीं सौकश्मं पापयिप्यं मां श्रियघोरकः अखिलं कवचं गुल्हं कुसुमकेशगुल्लभम् मूर्मङ्कमयं दिव्यं त्रैलोक्ये सारमुत्तमं दातव्यमवाच्यं च कवचं गुह्यमेश्वरि मस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय शरजन्मने न दातव्यं न श्रोतव्यमित्याज्ञां मामकाङ्क्षिणु परं श्रीमहिमानं च शृणु चास्य सुवर्मण अदीक्षितो यदा मन्त्री विद्यागृह्णुः पठेदिदं सदीक्षित इति गेयो मान्त्रिकः साधकोत्तमः यः पठेन्मनसा तस्य रात्रौ ब्राह्मे मुहूर्तके पूजाकाले निशीथे च तस्य हस्तेष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये पठेत् तव च राजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवच पाठनात् रजः सतततमो रूपमघोरकवचं पठेत् वाञ्छितं मनसा यद्यत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत् चिररौषिवे केवलेन सुभक्ष्ये च धारयन्मूर्ध्नि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते अचिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्या कीर्तिर्धनारोग्यलक्ष्मीवृद्धिर्न संशया जपेच्चाघोरविद्यां यो विनानेनैव वर्मणा तस्य विद्या जपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यसिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशि अघोरकवचं स्मरेत्
गोप्यं कपचराजेन्द्रं गोपनीयं सयोनिबद्ध इति श्रीरुद्रयामले तन्त्रे ईशसारोद्धारे तन्त्रे घोरसहस्रनामाख्ये कल्पे अघोरकवचं समाप्तम्। श्रीगणेशाय नमः। अथ घोरकवचं लिख्यते। श्री अघोरभैरवाय नमः। भैरवी उवाच भगवन् करुणाम्भोधे शस्त्रम्भो निधिपारग पुरास्माकं वरो दत्तः तं दातुं मे क्षमो भव। भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती। यत्किञ्चिन्मनसिष्टं स्यात् तदद्दातुं ते क्षमोऽस्म्यहम्। देवी उवाच अघोरस्य महादेव कवचं देवदुर्लभम्। शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच अघोरकवचं वक्ष्ये महामन्त्रमयं परम्। रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने। अस्य श्री अघोरकवचस्य महाकालभैरव ऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता। कृक्ष्मीं बीजं कश्मां शक्तिकश्मकीलकम्। श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः। अथ मन्त्र अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ अघोरो मे शिव पातु श्री मे घोरो ललाटकम्। ह्रीं घोरो मे अवतान्नेत्रे क्लीं घोरो मे अवताच्छिति। सौत्तरेभ्योऽवताङ्गदक्षिणा सम्पातु सर्वतः क्षं। खं पातु मे शर्वो घोर सर्वोऽवताङ्गलम्। घोरश्च मेऽवतात् स्कन्धौ हस्तौ ज्वलन्नमोऽवतु। ज्वलनः पातु मे वक्षः कुक्षिं प्रज्वलरुद्रकः। पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे अघोररूपभृत्। शिश्नं मे शूलपाणिश्च गुह्यं रुद्र सदावतु। कटिं मे अमृतमूर्तिश्च मेऽह्रेव्यान्नीलकण्ठकः। उरुचन्द्रजटपातु पातु मे त्रिपुरान्तकः। उरुचन्द्रजटपातु पातु मे त्रिपुरान्तकः। जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान्। अघोरोऽङ्घ्री च मे पातु पादौ मघोरभैरवः। पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽवतु। शिरसः पादपर्यन्तं पायान्मे घोरभैरवः। प्रप्राते भैरव पातु मध्याहे वटुकोऽवतु। सन्ध्यायां च महाकालो निशायां कालभैरवः। अर्धरात्रे
रात्रे स्वयं घोरो निशान्ते अमृतरूपधृत् पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे पश्चिमे सामवेदोऽध्यात्तुत्तरे अथर्ववेदकः आग्नेयामग्निर्व्यान्मा नैऋत्यानित्यचेतन वायं रौद्ररूपो व्यादैशान्यां कालशासनः ऊर्ध्वो व्यादूर्ध्वरेताश्च पाताले परमेश्वरः दश दिक्षु सदा पायादेव कालाग्निरुद्रक अग्निर्मां पातु कालाग्निर्वायोर्मां वायुभक्षक जलादौर्वामुख पातु पथि मां शङ्करोऽवतु निषण्णं योगध्येयो व्याद्गच्छन्तं वायुरूपभृत् गृहे सर्वसदा पातु बहिः पायादृशध्वज सर्वत्र सर्वदा पातु मां घोरोऽथ घोरक रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि द्यूते मारिभये राष्ट्रे प्रलये वादिनाकुले अघोरेभ्योऽथ घोरेभ्यो तान्मां घोरभैरः घोरघोरतरेभ्यो मा पायान्मन्मथ सङ्गरे सर्वतः सर्वेभ्यो भोजनावसरे हतु नमस्ते रुद्ररूपेभ्योऽवतु मां घोरभैरः सर्वत्र सर्वदा कालं सर्वाङ्गं सर्वभीतिषुहं यं रं लं वं शं शं सं हं लं श अघोरक अघोरास्त्राय फट् पातु अघोरो मां स भैरवः विस्मरितं च यत्स्थानं स्थलं यनरोमवर्जितं तत्सर्वं मामघोरो यान्मामथाघोर स भैरवः भार्यान् पुत्रान् सुहृद्वर्गान् कनया यद्वस्तु मामकम् तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरक स्नानेस्तवे जपे पाठे होमे यक्षरमघोरक अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः सौकश्मं पापयत्यं मां श्रियघोरकः अखिलं कवचं गुल्हं कुसुमकेशगुल्लकम् मूर्मङ्कमयं दिव्यं त्रैलोक्ये सारमुत्तमं दातव्यमवाच्यं च कवचं गुह्यमेश्वरि मस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय शरजन्मने न दातव्यं न श्रोतव्यमित्याज्ञां मामकां शृणु परं श्रीमहिमानं च शृणु चास्य सुवर्मण अदीक्षितो यदा मन्त्री विद्यागृह्णुः पठेदिदं सदीक्षित इति गेयो मान्त्रिकः साधकोत्तम यः पठेन्मनसा तस्य रात्रो ब्राह्मे मुहूर्तके पूजाकाले निशीथे च तस्य हस्तेष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये पठेत्तव च राजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवच पाठनात् रजः सतततमो रूपमघोरकवचं पठेत् वाञ्छितं मनसा यद्यत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत्त चिररौषिवे केवलेन सुभक्ष्ये च धारयन्मूर्ध्नि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते अचिरात्
यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्या कीर्तिर्धनारोग्यलक्ष्मीवृद्धिर्न संशया। जपेच्छाघोरविद्यां यो विनानेनैव वरमना तस्य विद्या जपं हीनं तस्माद्धर्मं सदा पठेत्। अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यसिद्धिं समायाति अघोरस्य प्रसादतः। इति श्रीदेवदेवेशि अघोरकवचं स्मरेत् गोप्यं कपचराजेन्द्रं गोपनीयं स्वयोनिवत्। इति श्रीरुद्रयामले तन्त्रे ईशसारोद्धारे तन्त्रे घोरसहस्रनामाख्ये कल्पे अघोरकवचं समाप्तम्। श्रीगणेशाय नमः। अथ घोरकवचं लिख्यते। श्री अघोरभैरवाय नमः। भैरवी उवाच भगवन् करुणाम्भोधे शस्त्रम्भो निधिपारग पुरास्माकं वरो दत्तः तन्दातुं मे क्षमो भव। भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती। यत्किञ्चिन्मनसिष्टं स्यात् तददातुं ते क्षमोऽस्म्यहम्। देवी उवाच अघोरस्य महादेव कवचं देवदुर्लभम्। शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच अघोरकवचं वक्ष्ये महामन्त्रमयं परम्। रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने। अस्य श्री अघोरकवचस्य महाकालभैरव ऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता। कृक्ष्मीं बीजं कश्मां शक्तिकश्मकीलकम्। श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः। अथ मन्त्र अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ अघोरो मे शिव पातु श्री मे घोरो ललाटकम्। ह्रीं घोरो मे अवतान्नेत्रे क्लीं घोरो मे अवताच्छिति। सौत्तरेभ्योऽवताङ्गदक्षिणा सम्पातु सर्वतः क्षं। खं पातु मे शर्वो घोर सर्वोऽवताङ्गलम्। घोरश्च मेऽवतात् स्कन्धौ हस्तौ ज्वलन्नमोऽवतु। ज्वलनः पातु मे वक्षः कुक्षिं प्रज्वलरुद्रकः। पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे अघोररूपभृत्। शिश्नं मे शूलपाणिश्च गुह्यं रुद्र सदावतु। कटिं मे अमृतमूर्तिश्च मेढ्रेव्यान्नीलकण्ठकः। गुरुचन्द्रजट पातु पातु मे त्रिपुरान्तकः।
उरुचन्द्रजट पातु पातु मे त्रिपुरान्तकः जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान् अघोरोऽङ्घ्री च मे पातु पादौ मघोरभैरवः पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽवतु शिरसः पादपर्यन्तं पायान्मे घोरभैरवः प्रप्राते भैरव पातु मध्याहे वटुकोऽवतु सन्ध्यायां च महाकालो निशायां कालभैरवः अर्धरात्रे स्वयं घोरो निशान्ते अमृतरूपधृत् पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे पश्चिमे सामवेदोऽव्यादुत्तरे अथर्ववेदकः आग्नेयामग्निर्व्यान्मा नैऋत्या नित्यचेतन वायां रौद्ररूपो व्यादैशान्यां कालशासनः ऊर्ध्वो व्यादूर्ध्वरेताश्च पाताले परमेश्वरः दश दिक्षु सदा पायादेव कालाग्निरुद्रक अग्निर्मां पातु कालाग्निर्वायोर्मां वायुभक्षक जलादौर्वामुख पातु पथि मां शङ्करोऽवतु निषण्णं योगध्येयो व्याद्गच्छन्तं वायुरूपभृत् गृहे शर्व सदा पातु बहिः पायादृशध्वज सर्वत्र सर्वदा पातु मां घोरोऽथ घोरक रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि द्यूते मारिभये राष्ट्रे प्रलये वादिनाकुले अघोरेभ्योऽथ घोरेभ्यो तान्मां घोरभैरः घोरघोरतरेभ्यो मा पायान्मन्मथ सङ्गरे सर्वतः सर्वेभ्यो भोजनावसरे हतु नमस्ते रुद्ररूपेभ्यो वतु मां घोरभैरवः सर्वत्र सर्वदा कालं सर्वाङ्गं सर्वभीतिषुहं यं रं लं वं शं शं सं हं लं श अघोरकः अघोरास्त्राय फट् पातु अघोरो मां सभैरवः विस्मरितं च यत्स्थानं स्थलं यनरोमवर्जितं तत्सर्वं मामघोरो यान्मामथाघोरसभैरवः भार्यान् पुत्रान् सुहृद्वर्गान् कनया यद्वस्तु मामकम् तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरक स्नाने स्तवे जपे पाठे होमे यक्षर्म घोरक अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः सौकश्मं पापयित्प्यं मां श्रियघोरकः अखिलं कवचं गुल्हं कुसुमकेशगुल्लभं मूर्मङ्कमयं दिव्यं त्रैलोक्ये सारमुत्तमं दातव्यमवाच्यं च कवचं गुह्यमेश्वरि मस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय शरजन्मने न दातव्यं न श्रोतव्यमित्याज्ञां मामकाङ्क्षिणु परं श्रीमहिमानं च शृणु चास्य सुवर्मण अदीक्षितो यदा मन्त्री विद्यागृह्णुः पठेदिदं सदीक्षित इति गेयो मान्त्रिकः साधकोत्तमः यः पठेन्मनसा तस्य रात्रो ब्राह्मे मुहूर्तके पूजाकाले निशीथे च तस्य हस्तेष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे
निर्भये पठेत् तव च राजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवच पाठनात् रजः सतततमो रूपमघोरकवचं पठेत् वाञ्छितं मनसा यद्यत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत् चिररौषिवे केवलेन सुभक्ष्ये च धारयन्मूर्ध्नि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते अचिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्या कीर्तिर्धनारोग्यलक्ष्मीवृद्धिर्न संशया जपेच्चाघोरविद्यां यो विनानेनैव वर्मणा तस्य विद्या जपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यसिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशि अघोरकवचं स्मरेत् गोप्यं कवच राजेन्द्रं गोपनीयं स्वयोनिवत् इति श्रीरुद्रयामले तन्त्रे ईशसारोद्धारे तन्त्रे घोरसहस्रनामाख्ये कल्पे अघोरकवचं समाप्तम् श्रीगणेशाय नमः। अथ घोरकवचं लिख्यते श्री अघोरभैरवाय नमः। भैरवी उवाच भगवन् करुणाम्भोधे शस्त्रम्भो निधिपारग पुरास्माकं वरो दत्तः तं दातुं मे क्षमो भव। भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती यत्किञ्चिन्मनसिष्टं स्यात् तद्दातुं ते क्षमोऽस्म्यहम्। देवी उवाच अघोरस्य महादेवकवचं देवदुर्लभम् शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच अघोरकवचं वक्ष्ये महामन्त्रमयं परम् रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने। अस्य श्री अघोरकवचस्य महाकालभैरव ऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता कृक्ष्मीं बीजं कष्मां शक्तिकष्मकीलकम् श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः। अथ मन्त्र अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ अघोरो मे शिव पातु श्रीमे घोरो ललाटकम् ह्रीं घोरो मे अवतान्नेत्रे क्लीं घोरो मे अवताच्छिति सौत्तरेभ्योऽवताङ्गदक्षिणा सम्पातु सर्वतः क्षम्
सुखं पातु मे शर्वो घोर सर्वोवताङ्गलम् घोरश्च मेऽवतात् स्कन्धौ हस्तौ ज्वलन्नमोऽवतु ज्वलनः पातु मे वक्षः कुक्षिं प्रज्वलरुद्रकः पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे अघोररूपभृत् शिश्नं मे शूलपाणिश्च गुह्यं रुद्र सदावतु कटिं मे अमृतमूर्तिश्च मेन्ह्रेव्यान्नीलकण्ठकः उरुचन्द्रजटपातु पातु मे त्रिपुरान्तकः उरुचन्द्रजटपातु पातु मे त्रिपुरान्तकः जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान् अघोरोऽङ्घ्री च मे पातु पादौ मघोरभैरवः पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽवतु शिरसः पादपर्यन्तं पायान्मे घोरभैरवः प्रप्राते भैरव पातु मध्याहे वटुकोऽवतु सन्ध्यायां च महाकालो निशायां कालभैरवः अर्धरात्रे स्वयं घोरो निशान्ते अमृतरूपधृत् पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे पश्चिमे सामवेदोऽध्यात्तरे अथर्ववेदकः आग्नेयामग्निर्व्यान्मा नैऋत्यानित्यचेतन वायां रौद्ररूपो व्यादैशान्यां कालशासनः ऊर्ध्वो व्यादूर्ध्वरेताश्च पाताले परमेश्वरः दश दिक्षु सदा पायादेव कालाग्निरुद्रक अग्निर्मां पातु कालाग्निर्वायोर्मां वायुभक्षक जलादौर्वामुख पातु पथि मां शङ्करोऽवतु निषण्णं योगध्येयो व्याद्गच्छन्तं वायुरूपभृत् गृहे सर्वसदा पातु बहिः पायादृशध्वज सर्वत्र सर्वदा पातु मां घोरोऽथ घोरक रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि द्यूते मारिभये राष्ट्रे प्रलये वादिनाकुले अघोरेभ्योऽथ घोरेभ्यो तान्मां घोरभैरः घोरघोरतरेभ्यो मां पायान्मन्मथ सङ्गरे सर्वतः सर्वेभ्यो भोजनावसरे हतु नमस्ते रुद्ररूपेभ्योऽवतु मां घोरभैरवः सर्वत्र सर्वदा कालं सर्वाङ्गं सर्वभीतिषुहं यं रं लं वं शं शं सं हं लं श अघोरक अघोरास्त्राय फट् पातु अघोरो मां सभैरवः विस्मरितं च यत्स्थानं स्थलं यनरोमवर्जितं तत्सर्वं मामघोरो यान्मामथाघोरसभैरवः भार्यान् पुत्रान् सुहृद्वर्गान् कनया यद्वस्तु मामकम् तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरक स्नानेस्तवे जपे पाठे होमे यक्षरमघोरक अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः सौकश्मं पापयत्यं मां श्रियघोरकः अखिलं कवचं गुल्हं कुसुमकेशगुल्लभं मूर्मङ्कमयं दिव्यं त्रैलोक्ये सारमुत्तमम्
उत्तमं दातव्यमवाच्यं च कवचं गुह्यमेश्वरी मस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय शरजन्मने न दातव्यं न श्रोतव्यमित्याज्ञां मामकां शृणु परं श्रीमहिमानं च शृणु चास्य सुवर्मण अदीक्षितो यदा मन्त्री विद्यागृह्णुः पठेदिदं स दीक्षित इति ज्ञेयो मान्त्रिकः साधकोत्तमः यः पठेन्मनसा तस्य रात्रौ ब्राह्मे मुहूर्तके पूजाकाले निशीथे च तस्य हस्तेष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये पठेत्तव च राजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवच पाठनात् रजः सतततमो रूपमघोरकवचं पठेत् वाञ्छितं मनसा यद्यत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत् चिररौषिवे केवलेन सुभक्ष्ये च धारयन्मूर्ध्नि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते अचिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्या कीर्तिर्धनारोग्यलक्ष्मीवृद्धिर्न संशया जपेच्चाघोरविद्यां यो विनानेनैव वर्मणा तस्य विद्या जपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यसिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशि अघोरकवचं स्मरेत् गोप्यं कवच राजेन्द्रं गोपनीयं सयोनिबद्ध इति श्रीरुद्रयामले तन्त्रे ईशसारोद्धारे तन्त्रे घोरसहस्रनामाख्ये कल्पे अघोरकवचं समाप्तमम् श्रीगणेशाय नमः। अथ घोरकवचं लिख्यते। श्री अघोरभैरवाय नमः। भैरवी उवाच भगवन् करुणाम्भोधे शस्त्रम्भो निधिपारग पुरास्माकं वरो दत्तः तं दातुं मे क्षमो भव। भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती यत्किञ्चिन्मनसिष्टं स्यात् तदद्दातुं ते क्षमोऽस्म्यहम्। देवी उवाच अघोरस्य महादेवकवचं देवदुर्लभम् शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच अघोरकवचं वक्ष्ये महामन्त्रमयं परम् रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने। अस्य श्री अघोरकवचस्य महाकालभैरव ऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता
कृक्ष्मीं बीजं कश्मां शक्तिकश्मकीलकम् श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः अथ मंत्र अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः ॐ अघोरो मे शिव पातु श्री मे घोरो ललाटकम् ह्रीं घोरो मे अवतान्नेत्रे क्लीं घोरो मे अवताच्छिति सौत्तरेभ्योऽवताङ्गदक्षिणा सम्पातु सर्वतः क्षं खं पातु मे शर्वो घोर सर्वोऽवताङ्गलम् घोरश्च मेऽवतात् स्कन्धौ हस्तौ ज्वलन्नमोऽवतु ज्वलनः पातु मे वक्षः कुक्षिं प्रज्वलरुद्रकः पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे अघोररूपभृत् शिश्नं मे शूलपाणिश्च गुह्यं रुद्र सदावतु कटिं मे अमृतमूर्तिश्च मेन्ह्रेव्यान्नीलकण्ठकः उरुचन्द्रजटपातु पातु मे त्रिपुरान्तकः उरुचन्द्रजटपातु पातु मे त्रिपुरान्तकः जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान् अघोरोऽङ्घ्री च मे पातु पादौ मघोरभैरवः पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽवतु शिरसः पादपर्यन्तं पायान्मे घोरभैरवः प्रप्राते भैरव पातु मध्याहे वटुकोऽवतु सन्ध्यायां च महाकालो निशायां कालभैरवः अर्धरात्रे स्वयं घोरो निशान्ते अमृतरूपधृत् पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे पश्चिमे सामवेदो व्यादुत्तरे अथर्ववेदकः आग्नेयामग्निर्व्यान्मा नैऋत्या नित्यचेतन वायां रौद्ररूपो व्यादैशान्यां कालशासनः ऊर्ध्वो व्यादूर्ध्वरेताश्च पाताले परमेश्वरः दश दिक्षु सदा पायादेव कालाग्निरुद्रक अग्निर्मां पातु कालाग्निर्वायोर्मां वायुभक्षक जलादौर्वामुख पातु पथि मां शङ्करोऽवतु निषण्णं योगध्येयो व्याद्गच्छन्तं वायुरूपभृत् गृहे सर्वसदा पातु बहिः पायादृशध्वज सर्वत्र सर्वदा पातु मां घोरोऽथ घोरक रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि द्यूते मारिभये राष्ट्रे प्रलये वादिनाकुले अघोरेभ्योऽथ घोरेभ्यो तान्मां घोरभैरः घोरघोरतरेभ्यो मा पायान्मन्मथ सङ्गरे सर्वतः सर्वेभ्यो भोजनावसरे हतु नमस्ते रुद्ररूपेभ्योऽवतु मां घोरभैरवः सर्वत्र सर्वदा कालं सर्वाङ्गं सर्वभीतिषुहं यं रं लं वं शं शं सं हं लं श अघोरक अघोरास्त्राय फट् पातु अघोरो मां स भैरवः विस्मरितं च यत्स्थानं स्थलं यनरोमवर्जितं तत्सर्वं मामघोरो यान्मामथाघोर स भैरवः भार्यान् पुत्रान् सुहृद्वर्गान् कनया यद्वस्तु मामकं तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरक स्नाने स्तवे जपे पाठे होमे
सौकश्मं पापयत्यम्मां श्रियघोरकः अखिलं कवचं गुल्हं कुसुमकेशगुल्लभम् मूरमङ्कमयं दिव्यं त्रैलोक्ये सारमुत्तमं दातव्यमवाच्यं च कवचं गुह्यमेश्वरि मस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय शरजन्मने न दातव्यं न श्रोतव्यमित्याज्ञां मामकाङ्क्षिणु परं श्रीमहिमानं च शृणु चास्य सुवर्मण अदीक्षितो यदा मन्त्री विद्यागृह्णुः पठेदिदं सदीक्षित इति गेयो मान्त्रिकः साधकोत्तमः यः पठेन्मनसा तस्य रात्रो ब्राह्मे मुहूर्तके पूजाकाले निशीथे च तस्य हस्तेष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये पठेत्तव च राजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवच पाठनात् रजः सतततमो रूपमघोरकवचं पठेत् वाञ्छितं मनसा यद्यत्तत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत्त चिररौ शिवे केवलेन सुभक्ष्ये च धारयन्मूर्ध्नि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते अचिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्या कीर्तिर्धनारोग्यलक्ष्मीवृद्धिर्न संशया जपेच्चाघोरविद्यां यो विनानेनैव वर्मणा तस्य विद्या जपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यसिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशि अघोरकवचं स्मरेत् गोप्यं कवच राजेन्द्रं गोपनीयं सयोनिबद्ध इति श्रीरुद्रयामले तन्त्रे ईशसारोद्धारे तन्त्रे घोरसहस्रनामाख्यकल्पे अघोरकवचं समाप्तमम् श्रीगणेशाय नमः। अथ घोरकवचं लिख्यते। श्री अघोरभैरवाय नमः। भैरवी उवाच भगवन् करुणाम्भोधे शस्त्रम्भो निधिपारग पुरास्माकं वरो दत्तः तं दातुं मे क्षमो भव। भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती यत्किञ्चिन्मनसिष्टं स्यात् तददातुं ते क्षमोऽस्म्यहम्। देवी उवाच अघोरस्य महादेव कवचं देवदुर्लभम् शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच अघोरकवचं वक्ष्ये महामन्त्रमयं परम् रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने।
अस्य श्री अघोरकवचस्य महाकालभैरव ऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता कृक्ष्मीं बीजं कश्मां शक्तिकश्मकीलकम् श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः अथ मन्त्र अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः ॐ अघोरो मे शिव पातु श्री मे घोरो ललाटकम् ह्रीं घोरो मे अवतान्नेत्रे क्लीं घोरो मे अवताच्युति सौत्तरेभ्योऽवताङ्गदक्षिणा सम्पातु सर्वतः क्षं खं पातु मे शर्वो घोर सर्वोऽवताङ्गलम् घोरश्च मेऽवतात्स्कन्धौ हस्तौ ज्वलन्नमोऽवतु ज्वलनः पातु मे वक्षः कुक्षिं प्रज्वलरुद्रकः पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे अघोररूपभृत् शिश्नं मे शूलपाणिश्च गुह्यं रुद्र सदावतु कटिं मे अमृतमूर्तिश्च मेढ्रेव्यान्नीलकण्ठकः उरुचन्द्रजटपातु पातु मे त्रिपुरान्तकः उरुचन्द्रजटपातु पातु मे त्रिपुरान्तकः जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान् अघोरोऽङ्घ्री च मे पातु पादौ मघोरभैरव पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽवतु शिरसः पादपर्यन्तं पायान्मे घोरभैरवः प्रप्राते भैरव पातु मध्याहे वटुकोऽवतु सन्ध्यायां च महाकालो निशायां कालभैरवः अर्धरात्रे स्वयं घोरो निशान्ते अमृतरूपधृत् पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे पश्चिमे सामवेदोऽध्यात्तरे अथर्ववेदकः आग्नेयामग्निर्व्यान्मा नैऋत्या नित्यचेतन वायां रौद्ररूपो व्यादैशान्यां कालशासनः ऊर्ध्वो व्यादूर्ध्वरेताश्च पाताले परमेश्वरः दश दिक्षु सदा पायादेव कालाग्निरुद्रक अग्निर्मां पातु कालाग्निर्वायोर्मां वायुभक्षक जलादौर्वामुख पातु पथि मां शङ्करोऽवतु निषण्णं योगध्येयो व्याद्गच्छन्तं वायुरूपभृत् गृहे सर्वसदा पातु बहिः पायादृशध्वज सर्वत्र सर्वदा पातु मां घोरोऽथ घोरक रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि द्यूते मारिभये राष्ट्रे प्रलये वादिनाकुले अघोरेभ्योऽथ घोरेभ्यो तान्मां घोरभैरः घोरघोरतरेभ्यो मां पायान्मन्मथ सङ्गरे सर्वतः सर्वेभ्यो भोजनावसरे हतु नमस्ते रुद्ररूपेभ्योऽवतु मां घोरभैरवः सर्वत्र सर्वदा कालं सर्वाङ्गं सर्वभीतिषुहं यं रं लं वं शं शं सं हं लं श अघोरकः अघोरास्त्राय फट् पातु अघोरो मां सभैरवः विस्मरितं च यत्स्थानं स्थलं यनरोमव
वर्जितं तत्सर्वं मामघोरो यान्मामथा घोरसभैरवः भार्यान् पुत्रान् सुहृद्वर्गान् कनया यद्वस्तु मामकम् तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरकः स्नानेस्तवे जपे पाठे होमे यक्षरमघोरकः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः श्मीमीं सौकश्मं पापयित्प्यं मां श्रियघोरकः अखिलं कवचं गुल्हं कुसुमकेशगुल्लभम् मूर्मङ्कमयं दिव्यं त्रैलोक्ये सारमुत्तमं दातव्यमवाच्यं च कवचं गुह्यमेश्वरि मस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय शरजन्मने न दातव्यं न श्रोतव्यमित्याज्ञां मामकाङ्क्षिणु परं श्रीमहिमानं च शृणु चास्य सुवर्मण अदीक्षितो यदा मन्त्री विद्यागृह्णुः पठेदिदं सदीक्षित इति गेयो मान्त्रिकः साधकोत्तमः यः पठेन्मनसा तस्य रात्रौ ब्राह्मे मुहूर्तके पूजाकाले निशीथे च तस्य हस्तेष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये पठेत्तव च राजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवच पाठनात् रजः सतततमो रूपमघोरकवचं पठेत् वाञ्छितं मनसा यद्यत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत् चिररौ शिवे केवलेन सुभक्ष्ये च धारयन्मूर्ध्नि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते अचिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्या कीर्तिर्धनारोग्यलक्ष्मीवृद्धिर्न संशयः जपेच्चाघोरविद्यां यो विनानेनैव वर्मणा तस्य विद्या जपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यसिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशि अघोरकवचं स्मरेत् गोप्यं कवच राजेन्द्रं गोपनीयं सयोनिबद्ध इति श्रीरुद्रयामले तन्त्रे ईशसारोद्धारे तन्त्रे घोरसहस्रनामाख्ये कल्पे अघोरकवचं समाप्तम्